चरकसंहिता सूत्रस्थानं पंचमोऽध्यायः मात्राशीतीयः। अथातो मात्राशीतीयमध्यायं व्याख्यास्यामः इति स्माह भगवानात्रेयः। मात्राशी स्यात् आहारमात्रा पुनरग्निबलापेक्षिणी। यावद्धि अस्याशनमशितमनुपहत्य प्रकृतिं यथाकालै जरां गच्छति तावदस्य मात्राप्रमाणं वेदितव्यं भवति। तत्र शालिषष्टिकमुद्गलावकपिञ्जलैर्न शशशरभ शम्बरादीनि आहारद्रव्याणि प्रकृतिलघून्यपि मात्रापेक्षीणि भवन्ति। तथा पिष्टेक्षुक्षीरविकृतितिलमाशानुपौदक पिशितादीनि आहारद्रव्याणि प्रकृतिगुरूण्यपि मात्रामेवापेक्षन्ते। न चैव मुक्ते द्रव्ये गुरुलाघवमकारणं मन्येत। लघूनि हि द्रव्याणि वायवग्निगुणबहुलानि भवन्ति, पृथ्वीसोमगुणबहुलानि इतराणि। तस्मात् स्वगुणादपि लघून्यग्निसन्धुक्षणस्वभावान्यल्पदोषाणि चोच्यन्तेऽपि सौहित्योपयुक्तानि गुरूणि पुनर्नाग्निसन्धुक्षणस्वभावान्यसामान्यात्। अतश्चातिमात्रं दोषवन्ति सौहित्योपयुक्तान्यन्यत्र व्यायामाग्निबलात् सैषा भवति अग्निबलापेक्षिणी मात्रा। न च नापेक्षते द्रव्यं द्रव्यापेक्षया च त्रिभागसौहित्यमर्धसौहित्यं वा गुरूणामुपदिश्यते। लघूनामपि च नातिसौहित्यमग्नेर्युक्त्यर्थम्। मात्रावधि अशनमशितमनुपहत्य प्रकृतिं बलवर्णसुखायुषा योजयति उपयोक्तारमवश्यमिति। भवन्ति चात्र गुरुपिष्टमयं तस्मात् तण्डुलान् पृथुकानपि न जातु भुक्तवान् खादेन्मात्रां खादेद् बुभुक्षितः। वल्लूरं शुष्कशाकानि शालूकानि बिसानि च नाभ्यसेद् गौरवान् मांसं कृशन् नैवोपयोजयेत्। कूर्चिकांश्च किलाटांश्च शौकरं गव्यमाहिषे मत्स्यान् दधि च माशांश्च यवकांश्च न शीलयेत्। षष्टिकांश्चालिमुद्गांश्च सैन्धवामलके यवान् आन्तरीक्षं पयः सर्पिर्जाङ्गलं मधु चाभ्यसेत्। तच्च नित्यं प्रयुञ्जीत स्वास्थ्यं येनानुवर्तते अजातानां विकाराणामनुत्पत्तिकरञ्च। अत ऊर्ध्वं शरीरस्य कार्यमक्षयजनादिकं स्वस्थवृत्तिमभिप्रेत्य गुणतः सम्प्रवक्ष्यते। सौवीरमैजनं नित्यं हितमक्ष्णोः प्रयोजयेत् पैचरात्रेष्टरात्रे वा श्रावणार्थे रसायजनम्। चक्षुस्तेजोमयं तस्य विशेषाच्छ्लेष्मतो भयं ततः श्लेष्महरं कर्म हितं दृष्टेः प्रसादनम्। दिवा तन्न प्रयोक्तव्यं नेत्रयोस्तीक्ष्णमैजनं विरेकदुर्बला दृष्टिरादित्यं प्राप्य सीदति। तस्मात् श्राव्यं निशायान्तु ध्रुवमैजनमिष्यते। यथा हि कनकादीनां मलिनां विविधात्मनां धौतानां निर्मला शुद्धिस्तैलचेलकचादिभिः एवं नेत्रेषु मर्त्यानामैजनाश्च्योतनादिभिः दृष्टिर्निराकुला भाति निर्मले नभसीन्दुवत्। हरेणुकां प्रियङ्गुयि च पृथ्वीकां केशरं नखं ह्रीवेरै चन्दनं पत्रं त्वगेलोशीरपद्मकं ध्यामकं मधुकं मांसि गुग्गुल्वगुरुशर्करम्। न्यग्रोधोदुम्बराश्वत्थ प्लक्षलोध्रत्वचः शुभाः वन्यं सर्जरसं मुस्तं शैलेयं कमलोत्पले। श्रीवेष्टकं शल्लकी च
शुकबर्हमथापि च पिष्ट्वा लिम्पेच्छरेशीकान् तां वर्तिंयवसन्निभाम् अङ्गुष्ठसंमितां कुर्यादष्टाङ्गुलसमां मृषक् शुष्कान् निगर्भान् तां वर्तीन् धूमनेत्रार्पितान् नरः स्नेहाक्तामग्निसम्प्लुष्टां पिबेत् प्रायोगिकीं सुखाम् वसाघृतमधूच्छिष्टैर्युक्तियुक्तैर्वरौषधैः वर्तिं मधुरकैः कृत्वा स्नैहिकीं धूममाचरेत् श्वेता ज्योतिष्मती चैव हरितालं मनःशिला गन्धाश्चागुरुपत्राद्या धूमं मूर्धविरेचने गौरवं शिरसः शूलं पीनसार्धावभेदकौ कर्णाक्षिशूलङ्कासश्च हिक्काश्वासौ गलग्रहः दन्तदौर्बल्यमास्रावः श्रोत्रघ्राणाक्षिदोषजः पूतिर्घ्राणास्य गन्धश्च दन्तशूलमरोचकः हनुमन्याग्रहः कण्डूः कृमयः पाण्डुतामुखे श्लेष्मप्रसेको वैश्वर्यङ्गलशुण्ड्युपजिह्विका खालित्यं पिञ्जरत्वं च केशानां पतनं तथा क्षवथुश्चातितन्द्रा च बुद्धेर्मोहोऽतिनिद्रता धूमपानात् प्रशाम्यन्ति बलं भवति चाधिकम् शिरोरुहकपालानामिन्द्रियाणां स्वरस्य च न च वातकफात्मानो बलिनोऽप्यूर्ध्वजत्रुजाः धूमवक्त्रकपानस्य व्याधयः स्युः शिरोगताः प्रयोगपाने तस्याष्टौ कालाः सम्परिकीर्तिताः वातश्लेष्मसमुत्क्लेशः कालेष्वेषु हि लक्ष्यते स्नात्वा भुक्त्वा समुल्लिख्य क्षुत्वा दन्तान् निगृह्य च नावनायिजननिद्रान्ते चात्मवान् धूमपो भवेत् तथा वातकफात्मानो न भवन्त्यूर्ध्वजत्रुजाः रोगास्तस्य तु पेयाः स्युरापानास्त्रिस्त्रयस्त्रयः परं द्विकालपायी स्यादन्नः कालेषु बुद्धिमान् प्रयोगे स्नैहिके त्वेकं वैरेच्यं त्रिचतुः पिबेत् हृत्कण्ठेन्द्रियसंशुद्धिर्लघुत्वं शिरसः शमः यथेरितानां दोषाणां सम्यक् पीतस्य लक्षणम् बाधिर्यमान्ध्यमूकत्वं रक्तपित्तं शिरोभ्रमम् अकाले चातिपीतश्च धूमः कुर्यादुपद्रवान् तत्रेष्टं सर्पिषः पानं नावनायिजनतर्पणम् स्नैहिकं धूमजे दोषे वायुः पित्तानुगो यदि शीतं तु रक्तपित्ते स्यात् श्लेष्मपित्ते विरूक्षणम् परन्त्वतः प्रवक्ष्यामि धूमो येषां विगर्हितः न विरिक्तः पिबेद्धूमं न कृते बस्ति कर्मणि न रक्ती न विषेणार्तो न शोचं न च गर्भिणी न श्रमे न मदे नामे न पित्ते न प्रजागरे न मूर्च्छा भ्रमतृष्णासु न क्षीणे नापि च क्षते न मद्यदुग्धे पीत्वा च न स्नेहं न च माक्षिकम् धूमं न भुक्त्वा दध्ना च न रूक्षः क्रुद्ध एव च न तालुशोषे तिमिरे शिरस्यभिहिते न च न शङ्खके न रोहिण्यान्न मेहे न मदात्यये एषु धूममकालेषु मोहात् पिबति यो नरः रोगास्तस्य प्रवर्धन्ते दारुणा धूमविभ्रमात् धूमयोग्यः पिबेद्दोषे शिरोघ्राणाक्षिसंश्रये घ्राणेनास्येन कण्ठस्थे मुखेन घ्राणपो वमेत् आस्येन धूमकवलान् पिबन् घ्राणेन नोद्वमेत् प्रतिलोमं गतो ह्याशु धूमो हिंस्याद्धि चक्षुषि
रुज्वङ्गचक्षुस्तच्चेताः सुपविष्टस्त्रिपर्ययम् पिबेच्छिद्रं पिधायैकन्नासया धूममात्मवान्। चतुर्विंशतिकन्नेत्रं स्वाङ्गुलीभिर्विरेचने 32 स्नेहे प्रयोगेऽध्यर्धमिष्यते। ऋजु त्रिकोशाफलितं कोलास्थ्यग्रप्रमाणितं बस्तिनेत्रसमद्रव्यं धूमनेत्रं प्रशस्यते। दूराद्विनिर्गतः पर्वच्छिन्नो नाडीतनुकृतः नेन्द्रियं बाधते धूमो मात्राकालनिषेवितः। यदा चोरश्च कण्ठश्च शिरश्च लघुतां व्रजेत् कफश्च तनुतां प्राप्तः सुपीतं धूममादिशेत्। अविशुद्धः स्वरो यस्य कण्ठश्च सकफो भवेत् स्तिमितो मस्तकश्चैवमपीतं धूममादिशेत्। तालुमूर्धा च कण्ठश्च शुष्यते परितप्यते। तृष्यते मुह्यते जन्तु रक्तं च स्रवतेऽधिकं। शिरश्च भ्रमतेत्यर्थं मूर्च्छा चास्योपजायते। इन्द्रियाण्युपतप्यन्ते धूमेत्यर्थं निषेविते। वर्षे वर्षेणु तैलं च कालेषु त्रिषु नाचरेत्। प्रावृट् शरद्वसन्तेषु गतमेघे नभस्तले नस्य कर्म यथा कालं यो यथोक्तं निषेवते। न तस्य चक्षुर्न घ्राणं न श्रोत्रमुपहन्यते। न स्युः श्वेता न कपिलाः केशाः श्मश्रूणि वा पुनः। न च केशाः प्रमुच्यन्ते वर्धन्ते च विशेषतः। मन्यास्तम्भः शिरःशूलमर्दितं हनुसंग्रहः। पीनसार्धावभेदौ च शिरः कम्पश्च शाम्यति। शिराः शिरः कपालानां सन्धयः स्नायुकण्डराः। नावनप्रीणिताश्चास्य लभन्तेऽभ्यधिकं बलम्। मुखं प्रसन्नोपचितं स्वरः स्निग्धः स्थिरो महान्। सर्वेन्द्रियाणां वैमल्यं बलं भवति चाधिकं। न चास्य रोगाः सहसा प्रभवन्त्यूर्ध्वजत्रुजाः। जीर्यतश्चोत्तमाङ्गेषु जरा न लभते बलम्। चन्दनागुरुणि पत्रं दार्वीत्वं मधुकं बलाम्। प्रपौण्डरीकं सूक्ष्मैलां विडङ्गं बिल्वमुत्पलम्। ह्रीबेरमभयं वन्यं त्वङ्मुस्तं सारिवां स्थिराम्। जीवन्तीं पृश्निपर्णी च सुरदारुशतावरीं। हरेणुं बृहतीं व्याघ्रीं सुरभीं पद्मकेशरम्। विपाचयेच्छतगुणे माहेन्द्रे विमलेऽम्भसि। तैलाद्दशगुणं शेषं कषायमवतारयेत्। तेन तैलं कषायेण दशकृत्वो विपाचयेत्। अथास्य दशमे पाके समांशैच्छागलं पयः। दद्यादेशोणुतैलस्य नावनीयस्य संविधिः। अस्य मात्रां प्रयुञ्जीत तैलस्यार्धपलोन्मिताम्। स्निग्धस्मिन्नोत्तमाङ्गस्य पिचुना नावनैस्त्रिभिः। त्र्यहाच्च सप्ताहमेतत् कर्म समाचरेत्। निवातोष्णसमाचारी हिताशी नियतेन्द्रियः। तैलमेतत्त्रिदोषघ्नमिन्द्रियाणां बलप्रदम्। प्रयुञ्जानो यथा कालं यथोक्ता नश्नुते गुणान्। आपोथिताग्रं द्वौ कालौ कषायकटुतिक्तकम्। भक्षयेद्दन्तपवनं दन्तमांसान्यबाधयन्। निहन्ति गन्धं वैरस्यै जिह्वा दन्तास्यजं मलम्। निष्कृष्य रुचिमाधत्ते सद्यो दन्तविशोधनं। करैजकरवीरार्कमालतीककुभासनाः। शस्यन्ते दन्तपवने ये चाप्येवं विधाद्रुमाः। सुवर्णरूप्यताम्राणि
त्रपुरीतिमयानि च। जिह्वा निर्लेखनानि स्युरतीक्ष्णान्यनृजूनि च। जिह्वामूलगतं यच्च मलमुच्छ्वासरोधि च। दौर्गन्ध्यं भजते तेन तस्माज्जिह्वां विनिर्लिखेत्। धार्याण्यास्येन वैशद्यरुचिसौगन्ध्यमिच्छता। जातीकटुकपूगानां लवङ्गस्य फलानि च। कक्कोलस्य फलं पत्रं ताम्बूलस्य शुभं तथा। तथा कर्पूरनिर्यासः सूक्ष्मैलायाः फलानि च। हन्वोर्बलं स्वरबलं वदनोपचयः परः। स्यात्परै च रसज्ञानमन्ये च रुचिरुत्तमा। न चास्य कण्ठशोषः स्यान्नौष्ठयोः स्फुटनाद्भयम्। न च दन्ताः क्षयं यान्ति दृढमूला भवन्ति च। न शूल्यन्ते न चाम्लेन हृष्यन्ते भक्षयन्ति च। परानपि खरान् भक्ष्यांस्तैलगण्डूषधारणात्। नित्यं स्नेहार्द्रशिरसः शिरः शूलं न जायते। न खालित्यं न पालित्यं न केशाः प्रपतन्ति च। बलं शिरः कपालानां विशेषेणाभिवर्धते। दृढमूलाश्च दीर्घाश्च कृष्णाः केशा भवन्ति च। इन्द्रियाणि प्रसीदन्ति सुत्वग्भवति चाननं। निद्रालाभः सुखं च स्यान्मूर्ध्नि तैलनिषेवणात्। न कर्णरोगा वातोत्था न मन्याहनुसङ्ग्रहः। नोच्चैः श्रुतिर्न बाधिर्यं स्यान्नित्यं कर्णतर्पणात्। स्नेहाभ्यङ्गाद्यथा कुम्भश्चर्म स्नेहविमर्दनात्। भवत्युपाङ्गादक्षश्च दृढः क्लेशसहो यथा। तथा शरीरमभ्यङ्गाद्दृढं सुत्वक् च जायते। प्रशान्तमारुताबाधं क्लेशव्यायामसंसहम्। स्पर्शनेभ्यधिको वायुः स्पर्शनै च त्वगाश्रितं। त्वच्चश्च परमभ्यङ्गस्तस्मात्तं शीलयेन्नरः। न चाभिघाताभिहतं गात्रमभ्यङ्गसेविनः। विकारं भजतेत्यर्थं बलकर्मणि वा क्वचित्। सुस्पर्शोपचिताङ्गश्च बलवान् प्रियदर्शनः। भवत्यभ्यङ्गनित्यत्वान्नरोल्पजर एव च। खरत्वं स्तब्धतारौक्ष्यं श्रमः सुप्तिश्च पादयोः। सद्य एवोपशाम्यन्ति पादाभ्यङ्गनिषेवणात्। जायते सौकुमार्यै च बलं स्थैर्यै च पादयोः। दृष्टिः प्रसादल्लभते मारुतश्चोपशाम्यति। न च स्याद्गृध्रसि वातः पादयोः स्फुटनं न च। न शिरास्नायुसङ्कोचः पादाभ्यङ्गेन पादयोः। दौर्गन्ध्यं गौरवं तन्द्रां कण्डूं मलमरोचकम्। स्वेदबीभत्सतां हन्ति शरीरपरिमार्जनम्। पवित्रं वृषमायुष्यं श्रमस्वेदमलापहम्। शरीरबलसन्धानं स्नानमोजस्करं परम्। काम्यै यशस्यमायुष्यमलक्ष्मीघ्नं प्रहर्षणं। श्रीमत्पारिषदं शस्तन्निर्मलाम्बरधारणम्। वृषं सौगन्ध्यमायुष्यं काम्यं पुष्टिबलप्रदम्। सौमनस्यमलक्ष्मीघ्नं गन्धमाल्यनिषेवणम्। धन्यं मङ्गल्यमायुष्यं श्रीमद्व्यसनसूदनम्। हर्षणं काम्यमोजस्यं रत्नाभरणधारणम्। मेध्यं पवित्रमायुष्यमलक्ष्मीकलिनाशनम्। पादयोर्मलमार्गाणां शौचाधानमभीक्ष्णशः। पौष्टिकं वृष्यमायुष्यं शुचिरूपविराजनं। केशश्मश्रुनखादीनां कल्पनं सम्प्रसाधनम्। चक्षुष्यं स्पर्शनहितं पादयोर्व्यसनापहम्।
बल्यं पराक्रमसुखं वृषं पादत्रधारणम् ईतेः प्रशमनं बल्यं गुप्त्यावरणशङ्करम् घर्मानिलरजोम्बुघ्नैः छत्रधारणमुच्यते स्खलतः सम्प्रतिष्ठानं शत्रूणाय च निषूदनम् अवष्टम्भनमायुष्यं भयघ्नं दण्डधारणम् नगरी नगरस्येव रथस्येव रथी यथा स्वशरीरस्य मेधावी कृत्येष्ववहितो भवेत् भवति चात्र मृत्युपायान् निषेवेत ये स्युर्धर्माविरोधिनः शममध्ययनै चैव सुखमेवं समश्नुते तत्र श्लोकाः मात्रा द्रव्याणि मात्राणि च संश्रित्य गुरुलाघवं द्रव्याणां गर्हितोऽभ्यासो येषां च शस्यते ऐजनं धूमवर्तिश्च त्रिविधा वर्तिकल्पना धूमपानगुणाः कालाः पानमानै च यस्य यत् व्यापत्तिचिह्नं भैषज्यं धूमो येषां विगर्हितः पेयो यथा यन्मयै च नेत्रै यस्य च यद्विधम् नस्य कर्मगुणा नस्तः कार्यै यच्च यथा यदा भक्षयेद्दन्तपवनै यथा यद्यद्गुणै च यत् यदर्थै यानि चास्येन धार्याणि कवलग्रहे तैलस्य ये गुणादिष्टाः शिरस्तैलगुणाश्च ये कर्णतैले तथाभ्यङ्गे पादाभ्यङ्गेऽङ्गमार्जने स्नाने वाससि शुद्धे च सौगन्ध्ये रत्नधारणे शौचे संहरणे लोम्नां पादत्रच्छत्रधारणे गुणा मात्राशितीयेऽस्मिंस्तथोक्ता दण्डधारणे इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने मात्राशितीयो नाम पञ्चमोऽध्यायः समाप्तः।